ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ तपोभिक्षीणपापानां शान्तानां वीतरागिणां मुमुक्षूणामपेक्षोऽयम् आत्मबोधोऽभिधीयते। द्वात्रिंशत्तमश्लोकतः उच्चारणं कुर्मः। अमनस्त्वान्न मे दुःख रागद्वेषभयादयः अप्राणो ह्यमनाः शुभ्र इत्यादिश्रुतिशासनात् निर्गुणो निष्क्रियो नित्यो निर्विकल्पो निरञ्जनः निर्विकारो निराकारो नित्यमुक्तोऽस्मि निर्मलः अहमाकाशवत् सर्व बहिरन्तर्गतोऽच्युतः सदा सर्वसमशुद्धो निस्सङ्गो निर्मलोऽचलः एवं निरन्तराभ्यस्ता ब्रह्मैवास्मीति वासना हरत्यविद्याविक्षेपान् रोगानिवरसायनम् एवम् एतावता
आत्मज्ञानानन्तरम् अर्थात आत्मनः विषये ज्ञात्वा आत्मसाक्षात्कारार्थं प्रयत्नः करणीयः भवति। तदर्थं कथं मननं करणीयं, कथं निदिध्यासनं करणीयम् इति विधिः सूच्यते, उपायः निर्दिश्यते। एतदर्थं सततं मननं कारयन्नस्ति भगवान् शङ्कराचार्यः एतेषां श्लोकानां द्वारा। पूर्वम् अस्माभिः दृष्टं यदा निरन्तरम् अभ्यासं कुर्मः तदा तेन निरन्तर अभ्यासेन अर्थात आत्मस्वरूप विषयकं सततं चिन्तनं क्रियते। अहं कः इति सततं यदा ध्यायते चिन्त्यते तदा अहं ब्रह्मास्मि इति भावः दृढः भवति। अहं मनुष्यः, अहं स्त्री, अहं पुरुषः, अहम् अमुकः इति एषा या भावना अस्ति अत्यंत सुदृढ़ भावना अस्ति। एतस्याः भावनायाः स्थाने अहं ब्रह्म अस्मि इति भावना दृढीकरणीया भवति। एषा भावना तदा एव दृढा भवति यदा आत्मस्वरूप विषयकं चिन्तनं सततं क्रियते। आत्मा इति किम्? अहं यस्य कृते उपयोगः क्रियते सः आत्मा इति। ब्रह्म इति किम्? ब्रह्म एव सर्वात्मस्वरूपेण अस्ति। तर्हि मम आत्मा इति तदपि ब्रह्म एव। अतः अहं कः इति विचारे कृते सति अहं ब्रह्म एव। एवं ब्रह्मणः स्वरूप ज्ञानं यत् प्राप्तमासीत् शास्त्रद्वारा, आचार्यद्वारा, आत्मनः स्वरूपमपि तदेव इति ज्ञातं शास्त्रद्वारा, आचार्यद्वारा। अहमपि ब्रह्म एव न अन्यत् इति ज्ञानमपि शास्त्रद्वारा, आचार्यद्वारा प्राप्यते। तत्र अनुभवस्य आधारः आवश्यकः भवति, स्वानुभवः। स्वानुभवः एव आत्मसाक्षात्कारः इति उच्यते। अतः तदर्थं निरन्तरम् अहं ब्रह्म एव अस्मि इति भावना इत्युक्ते अनात्मनः ये धर्माः अस्मासु एतावता प्रभावं जनयन्ति स्म ते अनात्मनः एव धर्माः इति ज्ञात्वा इतः परं तेषां यः प्रभावः अस्ति तस्मात् अहं दूरे अस्मि, निर्मुक्तः अस्मि। यतः ते धर्माः आत्मनः न सन्ति, अनात्मनः देहादिनां सन्ति इति निरन्तरं चिन्तनं यदा क्रियते तदा अहं देहः इति, अहम् इन्द्रियाणि अर्थात देहमधिकृत्य देहधर्माः, देहस्य जन्म, देहस्य मरणं, देहे रोगाः, इन्द्रियाणि अधिकृत्य इन्द्रियधर्माः अर्थात अहं मूकः, अहं बधिरः, अहं वाचालः, अहं गन्ता, अहं भोक्ता, अहं कर्ता इत्यादि ये धर्माः सन्ति इन्द्रियाणाम्, अंतःकरणानां, ते धर्माः मम तु नैव इति बोधः भवति। एवं यदा एष बोधः भवति तदा आत्मजागरणम् इति। उदाहरणं यथा कश्चन एकः भिक्षुकः
कथम भिक्षुकः जातः इति बाल्यावस्थायां केचन लुण्ठकाः तस्य बालस्य अपहरणं कृतवन्तः। शिशुः एव आसीत्। अनन्तरं ते कुत्रचित् दूरं गत्वा तं बालं त्यक्तवन्तः। सः बालः सामान्यैः बालैः सह पोषणं प्राप्य परिवारस्य कश्चनपि आधारः न आसीत्। तस्मात् पठनम् इत्यादिकं किमपि न प्राप्तं। कर्मकरः इव भिक्षुकः इव तस्य जीवनम् आसीत्। कश्चन तं दृष्ट्वा ज्ञातवान् एषः बालः तु अस्माकं राज्यस्य यः राजा अस्ति तस्य पुत्रः एव अस्ति, राजपुत्रः इति। तं बालं राज्ञः समीपं स्वीकृत्य तं दर्शितवन्तः राजानं। विधिवत् विधिपूर्वकं राजोपचारं प्राप्य सः बालः कुमारः अभवत्। यदा कुमारः अभवत् इदानीं सः युवराजः राजकुमारः अस्ति। तदा किम् अहं निर्धनः इति बोधः भवति, अहं भिक्षुकः इति बोधः तस्य तिष्ठति। पूर्वं ये अनुभवाः तस्य आसन्, परिस्थितिधर्माः ये आसन्, ते धर्माः सर्वेपि दूरं गताः भवन्ति। इदानीं तस्य राजधर्मानुसारम् अहं राजपुत्रः इति एव तस्य स्मरणे तिष्ठति। एवमेव आत्मनः ज्ञानानन्तरमपि भवति। अतः आत्मज्ञानस्य अर्थात आत्मज्ञानं प्राप्य निरन्तरम् अहं ब्रह्मास्मि इति भावना इत्युक्ते अनात्मधर्माणां निराकरणं सततं करणीयं भवति। तेन ये केपि विक्षेपाः मलदोषाः सन्ति, अज्ञानमस्ति, तत्सर्वमपि संशयाः ते सर्वेपि दूरं भवन्ति। एकेन उपायेन यथा रोगाः औषधिद्वारा दूरं गच्छन्ति तथैव एतेपि मलरूपरोगाः, कषायरूपरोगाः एषः यः औषधिः अस्ति तेन दूरं गच्छन्ति इति पूर्वश्लोके सूचितम्। इदानीं पुनः तमेव विषयं जीवब्रह्म ऐक्यविषयः अस्ति। अर्थात अहं ब्रह्मास्मि इति एतमेव अंशं दृढीकर्तुम् इतोपि आचार्यः अग्रिमश्लोकम् अवतारयति। केषुचित् ग्रन्थेषु पूर्वश्लोकः अनन्तरं दृश्यते, एषः श्लोकः पूर्वमेव दृश्यते क्रमं प्रति आनेतुं। तथा अत्र कर्तुम् आवश्यकता नास्ति। मननं सततं संशयनिवारणाय प्रचलति, निदिध्यासनप्रक्रिया प्रचलति, निदिध्यासनसमये किं किम् अवधातव्यम् इति सर्वम् आचार्यः सूचयितुम् इच्छति। अतः तदनुसारम् आचार्यः अत्र निर्दिशन् अस्ति। एवम् अग्रिमश्लोकं पश्यामः। जीवब्रह्मैक्यं दृढीकर्तुं पुनः अग्रिमं श्लोकं भगवान् सूचयति। नित्यशुद्धविमुक्तैक मखण्डानन्दमद्वयम् सत्यं ज्ञानमनन्तं यत् परब्रह्माहमेव तत्।
परब्रह्मात्मदेव नित्यशुद्धविमुक्तैकम् अखण्डानन्दमद्वयम् अखण्डानन्दमद्वयम् सत्यं ज्ञानानन्दं ज्ञानानन्दं यत् परब्रह्ममेव तत् नित्यशुद्ध विमुक्तैकम अखंडानंदम अद्वयम सत्यम ज्ञानम अनंतम यत् परब्रह्म अहम एव तत्। पदच्छेदः अन्वयः अपि बहु सरलः अस्ति। अहमेव तत् नित्यशुद्ध विमुक्तैकम् अखंडम आनंदम अद्वयम परब्रह्म अस्मि। अत्र अधः सत्यम ज्ञानम अनंतम इति ब्रह्मणः स्वरूप लक्षणं श्रुतिषु उच्यते। तत् अत्र उदाहृतमस्ति। अतः अन्वये वयं तदेवं स्वीकुर्मः। इन्टु ब्रेकेट् श्रुतिषु यत् सत्यं ज्ञानम् अनन्तम् इति उच्यते। एवमन्वयः अहमेव तत् नित्यशुद्धविमुक्तैकम् अखण्डम् आनन्दम् अद्वयं परब्रह्म अस्मि। श्रुतिषु यत् सत्यं ज्ञानम् अनन्तम् इति उच्यते इति अन्वयः। शब्दार्थं पश्यामः। अन्वयानुसारम् अहमेव अर्थात् साधकः ध्यानावस्थायाम् इदानीं चिन्तयन् अस्ति। अहमेव तत् तत् इत्युक्ते तत् परमात्मतत्त्वं यदस्ति तत् तत् कीदृशमस्ति? नित्यशुद्धविमुक्तैकम् अर्थात् नित्यशुद्धं विमुक्तं च एकं च अखंडं च आनंदस्वरूपम् अद्वयं परब्रह्म परमात्म तत्त्वम् इति। श्रुतिषु यस्य स्वरूप निर्धारणं क्रियते सत्यं ज्ञानम् अनन्तम् इति। पदं स्वीकृत्य इदानीम् अर्थं पश्यामः। एकम् अस्माभिः अवधातव्यं। सर्वशास्त्रेषु ब्रह्म इत्यस्य स्वरूपं किम् इति एकसमानतया उच्यते। ब्रह्मणः द्विधा निर्देशः स्वरूप निर्देशः भवति शास्त्रेषु। एकं तटस्थलक्षणेन द्वितीयं स्वरूपलक्षणेन। ब्रह्मणः तटस्थतया स्वरूप तस्य रूपनिर्धारणं क्रियते। तटस्थतया इत्युक्ते साक्षात् ब्रह्मणः स्वरूपनिर्देशः तत्र नास्ति, परन्तु अनात्म अंशानां निराकरणेन इति। स्वरूपनिर्धारणं यदा क्रियते तदा स्वरूपतः ब्रह्म कथमिति तद्विषये उच्यते। तैत्तरीयश्रुति अस्ति तत्र सत्यं ज्ञानमनन्तं ब्रह्म इति उच्यते। तत्र यत् सत्यं ज्ञानमनन्तं ब्रह्म इति उच्यते तत् तस्य निर्धारणम् अर्थात स्वरूपतः ब्रह्मणः निर्धारणं क्रियते।
श्लोकस्य प्रथमं चरणं पश्यामः। नित्यशुद्धविमुक्तैकम् अखण्डानन्दमद्वयम् इति। नित्यशब्दः शुद्धशब्देन सह अपि अन्वयं प्राप्नोति, विमुक्तशब्देन सह अपि अन्वयं प्राप्नोति। सामान्यतः सर्वदा भगवत्पादाचार्यः नित्यशुद्धबुद्धमुक्त स्वभावः इति वदति। अर्थात् ब्रह्म कीदृक् अस्ति? नित्यशुद्धं, नित्यबुद्धं, नित्यमुक्तम् इति स्वभावः ब्रह्मणः। नित्यशुद्धम् इत्युक्ते सदा सर्वदा निर्मलमेव स्वच्छमेव। नित्यशुद्धं कथम्? असंगत्वात्, कदापि केनापि सह ब्रह्मणः संगः न प्राप्यते एव। कर्मादि कर्तृत्वादि किमपि ब्रह्मणि न भवन्ति। नित्यविमुक्तम् इत्युक्ते अकर्तृत्वात्, कर्ता अस्ति चेत् बंधनं प्राप्नोति। यः कर्म करोति सः कर्मफलं प्राप्नोति। कर्म अनुसारं कर्मफलं, कर्मफलानुसारं तस्य भोगः, तदेव तस्य बंधनं, रागद्वेष प्राप्तिः। ब्रह्म तु स्वयं अकर्ता, अकर्तृत्वात् नित्यमुक्तता ब्रह्मणि। एवं नित्यशुद्धं नित्यमुक्तम्। केवलं नित्यपदम् अपि स्वीकृत्य अर्थः क्रियते। ब्रह्म नित्यं, नित्यम् इत्युक्ते सर्वकालेषु सदा सर्वदा यत् तत्त्वं तिष्ठति तत् नित्यं तत्त्वमस्ति, नित्यं ब्रह्म। एवं अद्वितीयत्वात् एकमपि अस्ति। अर्थात् असंगत्वात् नित्यशुद्धम्, अकर्तृत्वात् नित्यविमुक्तम्, अविनाशित्वात् अजादित्वात् अजत्वात् नित्यम्, अद्वितीयत्वात् एकम्। एकमेव ब्रह्म अस्ति, अद्वितीयम् अस्ति, नान्यत् किंचित् तद्विहाय। एवं एतत् चैतन्यं ब्रह्म सर्वभेदरहितः अस्ति। अद्वयम्, अद्वयम् इत्युक्ते द्वितीयः नास्ति, द्वितीयः इत्येव भेदः उच्यते। भेदाः अपि त्रिधा भवन्ति। सजातीय भेदः, विजातीय भेदः, स्वगत भेदश्च इति त्रिधा भेदाः भवन्ति। सजातीय भेदाः इत्युक्ते स्वस्य जातौ अन्येषां। विजातीय भेदः इत्युक्ते स्वजातिं त्यक्त्वा अन्यजातिः। जाति शब्दः तर्कशास्त्रे प्रसिद्धः। एवं स्वगत भेदरहितः इत्युक्ते, स्वगत भेदः इत्युक्ते एकस्मिन् एव अन्य अंग उपांगानां भेदः। विद्यारण्य स्वामिनः एतेषां त्रयाणां भेदानाम् एकं बहु सुन्दरम् उदाहरणरूपं श्लोकं वदन्ति। वृक्षस्य स्वगतो भेदः पत्रपुष्पफलादितः। वृक्षस्य स्वगतो भेदः पत्रपुष्पफलादितः। वृक्षान्तरात् सजातीयो विजातीयः शिलादितः। वृक्षस्य स्वगतः भेदः। एकः वृक्षः अस्ति,
एक एव वृक्षः तस्मिन् वृक्षे पत्रं पुष्पं फलं शाखाः इति एकस्य वृक्षस्य स्वगतभेदः अस्ति, अर्थात वृक्षगतभेदः। यथा एकः मनुष्यः एकस्य मनुष्यस्य पादौ हस्तौ नेत्रे नासिका शिरः उदरम् इति विविधांगदृष्ट्या भेदः, अथवा एकमेव कुलं चेत् तस्मिन् एकस्मिन् कुले बहूनि गोत्राणि सन्ति। कश्यप इति एकं गोत्रं, ततः पुनः अन्यानि बहूनि गोत्राणि, अर्थात एकस्य कुलस्य अपि विविधशाखाः भवितुमर्हन्ति। अतः शाखा प्रवरः इत्यादि दृष्ट्या भेदः इति स्वगतभेदः उच्यते। विजातीयभेदः इत्युक्ते किम्? वृक्षान्तरात् सजातीयः विजातीयः शिलादितः। वेदद्वयं पश्यामः। आदौ सजातीयभेदः, वृक्षान्तरात् एकः वृक्षः, किम् एकः एव वृक्षः अस्ति? अन्येपि वृक्षाः सन्ति। अन्ये ये वृक्षाः सन्ति ते अपि वृक्षाः एव खलु, अतः ते सजातीयाः भेदाः। विजातीयः भेदः इत्युक्ते वृक्षान् सर्वान्, जगतः सर्वान् वृक्षान् विहाय जगति अन्यदपि अस्ति। नदी, पर्वतः, भूमिः, गृहाणि, भवनानि, नक्षत्रं, तारकाः, एते सर्वेपि सन्ति। अतः वृक्षं विहाय इत्युक्ते वृक्षजातित्वं विहाय अन्यद्यदस्ति तद् वृक्षान्तरम् इति उच्यते, तद् विजातीयः। एवं ब्रह्मणि एकम् एव अद्वयं परमात्म तत्त्वं ब्रह्म अस्मि। तस्मिन् ब्रह्मणि स्वगत भेदाः केऽपि सन्ति, केऽपि न सन्ति। तस्मिन् ब्रह्मणि सजातीय भेदाः भवेयुः खलु। अन्यदेकं ब्रह्म स्यात्। यथा नारायणः एकः, शिवः एकः, ब्रह्मा एकः इति अन्य ईश्वरः अस्ति खलु। तथैव ब्रह्म अपि अन्यत् किमपि स्यात्, अन्यदपि भवेत्? नास्ति। ब्रह्म एव नारायण रूपेण, ब्रह्म एव शिव रूपेण, ब्रह्म एव ब्रह्मा रूपेण, ब्रह्म एव सर्वरूपेण अस्ति। एकमेव अद्वयं ब्रह्म परमात्म तत्त्वम् अस्ति। तस्मिन् परमात्म तत्त्वे अन्यत् किमपि परमात्म तत्त्वम् अपि भवितुं नार्हति, एकमेव अद्वयमस्ति। अतः तस्य सजातीय भेदः अपि, अर्थात् ब्रह्मणः कश्चन भ्राता अन्यत् ब्रह्म तदपि नास्ति। विजातीय भेदः अपि नास्ति, ब्रह्म विहाय अन्यः कोऽपि तदपि नास्ति। एकमेव अद्वितीयम्। एकं सद्विप्रा बहुधा वदन्ति, भिन्न भिन्न रूपेण उच्यते, परन्तु ब्रह्म परमात्म तत्त्वं तु एकमेव अस्ति। एवं एकः अपि भेदः तस्मिन् नास्ति, तस्मात् तत् ब्रह्म एकम् अद्वयमेव इति। अखण्डम् इत्युक्ते किम्? ब्रह्म यदि परिच्छिन्नं भवति तर्हि खण्डम् इति भवितुमर्हति। ब्रह्म परिच्छिन्नं न भवति। यद्यपि एतस्मिन्
परमात्मनि अधिष्ठान चैतन्य एव संपूर्णं ब्रह्मांडं स्थितमस्ति। ब्रह्मांडे सर्वाणि अपि तत्त्वानि सन्ति। उपाधयः जीवाः सर्वेपि जड़ चेतन रूपेण यत्किमपि या कापि सृष्टि अस्ति तत्रैव अस्ति। परन्तु तस्मात् ब्रह्म परिच्छिन्नं न भवति। उपाधि दृष्ट्या भिन्न भिन्न रूपेण यद्यपि दृश्यते तथापि ब्रह्म परिच्छिन्नं नास्ति। एकः देहः, तस्मिन् देहे परमात्मा ब्रह्म अस्ति। अपरः देहः, अपरस्मिन् देहे अपि परमात्मा ब्रह्म अस्ति। बहवः देहाः सन्ति, सर्वदेहेषु भिन्न भिन्न रूपेण दृश्यमान देहाः सन्ति। सर्वदेहेषु परमात्मा अस्ति। यथा देह पृथक्ता अस्ति तथा परमात्मा पृथक्ता नास्ति। परमात्मा तु एकः एव अस्ति। अतः परमात्मनि परिच्छिन्नता नास्ति। परिच्छिन्नता नास्ति, तस्मात् कारणात् अपरिच्छिन्नः अर्थात् अखण्डम् इति उच्यते ब्रह्म। अव्ययत्वात् निरवयवत्वात् अद्वयम् अनन्तत्वात् अनंत परमात्मत्वमस्ति। एवं ब्रह्मणः अत्र स्वरूपमुक्तं नित्यशुद्ध विमुक्तैकम् अखण्डम् आनन्दमद्वयम्। आनंदस्वरूपं ब्रह्म अर्थात सत् चित् आनंद इति पदत्रयस्य प्रयोगः ब्रह्मणः स्वरूपविषये क्रियते। ब्रह्म सत्स्वरूपमस्ति। सर्वदा सदा सर्वदा सर्वकालेषु सर्वपदार्थेषु सर्वत्र ब्रह्म अस्ति इति सत्स्वरूपता। चित्स्वरूपता इत्युक्ते ज्ञानरूपता। ब्रह्म ज्ञानस्वरूपमस्ति। आनंदस्वरूपता अर्थात सुखस्वरूपता। ब्रह्म परमानंदरूपमस्ति। एवं सच्चिदानंद रूपः एव परमात्मा ब्रह्म इति अस्माभिः सदा सर्वदा दृश्यते। आचार्यैः सूच्यते। अस्माकम् अनुभवः अपि तथा भवति। एवम् उक्त्वा श्रुतिः किं वदति? एवं स्वात्मानं सदा सर्वदा चिन्तयति साधकः। सः साधकः सदा सर्वदा चिन्तयन् किं भावयति? श्रुतिषु ब्रह्मणः एतदेव स्वरूपम् उक्तमस्ति, तदेव स्वरूपं मम आत्मनः इत्यपि अस्ति। अतः सत्यं ज्ञानम् अनन्तं ब्रह्म इति स्वरूपम्। ब्रह्म सत्यस्वरूपं, ब्रह्म ज्ञानस्वरूपं, ब्रह्म अनन्तस्वरूपम्। सत्यस्वरूपम् इति उक्ते सति मिथ्या बाधः भवति। यदा सत्यं सत्यस्वरूपम् इति वदामः तदा मिथ्या इति तस्य निराकरणं भवति। त्रिषु कालेषु ब्रह्म परमात्मा वर्तते एव इति सूचितं भवति। अस्माभिः बहुवारं चिन्तितमस्ति। त्रिषु कालेषु अर्थात सर्वदा, सर्वस्थानेषु अर्थात सर्वत्र, सर्वरूपेषु अर्थात सर्वेषु परमात्मा विद्यमानः अस्ति। पूर्वमपि आसीत्, अनन्तरमपि भविष्यति, इदानीम् अस्ति इति तु अनुभवः। अतः परमात्मनः अभावः कदापि न भवति इत्येव सूचयितुं सत्स्वरूपम् उच्यते। परमात्मा ज्ञानस्वरूपः अस्ति, स्वयं प्रकाशस्वरूपः अस्ति। तावदेव न, जगतः अनात्मतत्त्वस्य ज्ञानमपि परमात्मा एव। परमात्मा ज्ञानात् एव परमात्मा ज्ञानस्वरूपः, तस्मादेव जगतः अनात्मनः अपि ज्ञानं सम्भवति।
चिन्तयतु एकं सामान्यम् उदाहरणम्। अहं यावदपि पश्यामि तस्य ज्ञानं प्राप्नोमि वा न? मुखे यत्किमपि अहं स्थापयामि तस्य रसस्य ज्ञानं भवति वा न? अहं यत्किमपि शृणोमि तस्य ज्ञानं भवेत् न वा? एवं सर्वेषाम् इन्द्रियाणां द्वारा यः कश्चन विषयः बुध्यते अवबुध्यते तस्य बोधः कदा पर्यन्तम् अस्ति? यदा अहम् अस्मि। अहं तु सर्वदा अस्मि इति सत्यं, ब्रह्म सर्वदा अस्ति, परन्तु उपाधि दृष्ट्या यदि विचारयामः अनात्म विषयानां ज्ञानम् उपाधि द्वारा संभवति। अतः आधिः यावत् काल पर्यन्तम् अस्ति तावत् काल पर्यन्तम् उपाधि विषयकं ज्ञानं। चिन्तयामः मरणानन्तरं देहः यदा भूम्यां भवति तदा कस्य विषयस्य बोधः भवति? किं ज्ञायते? अर्थात एतेन देहेन ज्ञातुम् अपि आत्मतत्त्वस्य आवश्यकता अस्ति। आत्मतत्त्वं विना एतस्मात् देहात् अपि किमपि बोद्धुं न शक्यते। तावदेव न, सुषुप्तौ अपि नास्ति कश्चन बोधः। यतः देहेन सह सूक्ष्मदेहः इन्द्रियाणि सर्वाणि अपि लयं प्राप्नुवन्ति, स्वकारणे भवन्ति। अतः जगदेवमेव अस्ति। वयं रात्रौ शयनं कुर्मः तदानीं जगत् सर्वं विलीनं भवति इति नास्ति। तदानीं सूर्यः कुत्रचित् प्रकाशं करोति, जगतः कस्मिंश्चित् भागे प्रकाशते, चन्द्रः अपरस्मिन् भागे प्रकाशं करोति, नद्यः प्रवहन्ति, तेषां निशाचराणां कार्याणि प्रचलन्ति। यस्मिन् भागे सूर्यः अस्ति तस्मिन् भागे तेषां दिनमस्ति, तत्र तेषां कार्याणि प्रचलन्ति। परन्तु मम कश्चनपि किंचनपि बोधः नास्ति। किमर्थम्? यतः यैः इन्द्रियैः अनात्मनः बोधः प्राप्यते तानि इन्द्रियाणि लयं प्राप्नुवन्ति। अतः इन्द्रियाणां कार्यार्थमपि देहस्य कार्यार्थमपि चैतन्यस्य आवश्यकता भवति। तत् चैतन्यम् अहमेव। अतः परमात्म तत्त्वम् एव सर्व विषयानां प्रकाशकः अस्ति, ज्ञानस्वरूपः अस्ति। तदर्थमुच्यते तस्य भासा सर्वमिदं विभाति न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। कठोपनिषदि आगमिष्यति, तस्मादेव उच्यते। एवं परमात्म तत्त्वं ज्ञान स्वरूपमिति कथनेन जड़तायाः निवारणं भवति। सत्स्वरूपमिति कथनेन, सत्यमिति कथनेन मिथ्यात्वस्य निवारणं भवति। ज्ञानम् इति कथनेन जड़तायाः निवारणं भवति। अनन्तं ब्रह्म इति कथनेन सर्वव्यापकत्वं सिद्धं भवति, परिच्छिन्नता निवारिता भवति, उपाधिगत भेदाः सर्वे निवारिताः भवन्ति इति। अनन्तं ब्रह्म अर्थात आकाशवत् सर्वव्यापकः सर्वव्यापकं ब्रह्म इति। देशगत कालगत वस्तुगत कापि मर्यादा ब्रह्मणि नास्ति इति सिद्धम्। एतदेव ब्रह्म आत्मा इति
श्रुतिषु सर्वत्र उच्यते। वयं ध्यानपूर्वकं पश्यामः चेत् चत्वारि महावाक्यानि कथम् अहं ब्रह्म इति पर्यन्तम् आनयन्ति। प्रज्ञानं ब्रह्म इति ब्रह्मणः स्वरूपम् उक्तम्। अनन्तरम् अयं यत् प्रज्ञानं तदेव अयम् आत्मा ब्रह्म। अयम् आत्मा किमस्ति? ब्रह्म अस्ति। अयं यदात्मा ब्रह्म इति उच्यते तदेव तत्त्वमसि। तदानीं बोधः कः? अहं ब्रह्मास्मि। एवं सर्वत्र श्रुतिषु एतेन क्रमेण एव सर्वत्र बोधः प्राप्यते। अन्ततो गत्वा आत्मा अर्थात् किं? चैतन्यम्। चैतन्यम् इत्युक्ते किं? ब्रह्म। एवं चेत् आत्मा इत्युक्ते चैतन्यं, चैतन्यम् इत्युक्ते ब्रह्म, ब्रह्म इति चैतन्यं, चैतन्यम् इति आत्मा। एवं चेत् अहमात्मा इति अहं कः? अहं ब्रह्म एव। एवं सदा सर्वदा चिन्तनं कुर्यात् इति एतेन श्लोकेन सूचितं भवति। एकवारं श्लोकस्य उच्चारणं कुर्मः। नित्यशुद्धविमुक्तैकम् नित्यशुद्धविमुक्तैकम् अखण्डानन्दमद्वयम् अखण्डानन्दमद्वयम् सत्यं ज्ञानमनन्तं यत् सत्यं ज्ञानमनन्तं यत् परं ब्रह्माहमेव तत्। परब्रह्ममेव तत्। एवम् आत्मनः ज्ञानाय त्रिधा साधनमुच्यते। एकं श्रवणं, द्वितीयं मननं, तृतीयं निदिध्यासनम्। श्रवणद्वारा आत्मनः परोक्ष ज्ञानं भवति। इत्युक्ते यदि उत्तमः अधिकारी अस्ति तर्हि तस्य अपरोक्ष ज्ञानमपि भवितुम् अर्हति। एकवारं श्रुत्वा अपि सः आत्मस्वरूपम् अवगच्छति, तस्य आत्मसाक्षात्कारः भवितुम् अर्हति। परन्तु उत्तमः कश्चन अधिकारी अस्ति चेत्, इत्युक्ते बहूनां जन्मनां सतत प्रयासेन इदानीं तस्य एतत् क्षणम् एतस्मिन् जन्मनि एकवारं जीवात्म ऐक्यं श्रुत्वा तस्य बोधः भवति। एकेन श्रवणेन अथवा श्रवणमात्रेण तस्य बोधः भवति, अपरोक्षतया तस्य ज्ञानं भवति। परन्तु कश्चन विरलः सः तादृशः अधिकारी, उत्तम अधिकारी इति उच्यते। वारं वारं श्रुत्वा मननं कृत्वा तदनन्तरम् आत्मज्ञानं तस्य यदा दृढं भवति, आत्मसाक्षात्कारः भवति, तदा सः मध्यम अधिकारी इति वक्तुं शक्यते। किञ्चित् मननं करोति, साक्षात्कारः भवति। तृतीयकोटौ अपि वयं सर्वे तथा भवामः, ये श्रवणं कृत्वा आत्मज्ञानं तु प्राप्तम्, आत्मा कः इति तु ज्ञातः, परन्तु एतत् ज्ञानं साक्षात्काररूपेण नास्ति, अनुभवरूपेण नास्ति। साक्षात्कारः इत्युक्ते अनुभवः, अनुभवरूपेण नास्ति। कीदृशं ज्ञानम् अस्ति? परोक्षज्ञानम् अस्ति। यदा साक्षात्कृतं भवति तदेव अपरोक्षत्वं भवति। अतः अपरोक्षज्ञानाय तेन किं करणीयं भवति? श्रवणेन ज्ञानम् अभवत्, अनन्तरं
तेन अपरोक्षं कर्तुं मननं करणीयं भवति। मननम् इत्यपि एका प्रक्रिया एव, यथा श्रवणमिति ज्ञानस्य कृते प्रक्रिया, तथैव मननमिति संशयनिवारणाय प्रक्रिया। ये केऽपि संशयाः भवन्ति, अहं कथं ब्रह्म भवितुम् अर्हामि इति ये संशयाः सन्ति, अथवा जगत् सर्वम् एतत् कथं ब्रह्म भवितुम् अर्हति इति एते ये संशयाः भवन्ति, ते सर्वे संशयाः दूरं गच्छन्ति। अतः संशय निवारणाय, संशय निराकरणाय मननम् आवश्यकं भवति। यत् ब्रह्मणः विषये, आत्मस्वरूप विषये श्रुतं ज्ञातं, जगतः स्वरूपं किं, ब्रह्मणः स्वरूपं किं, आत्मा कः, जगत् किं, एतत् सर्वं यत् ज्ञातं, आत्म अनात्मनोः भेदः यः ज्ञातः अस्ति, तद्विषये निरन्तरं चिन्तनम्, तदेव उच्यते संशय निवारणम्। अर्थात मनसि ये संशयाः सन्ति, तेषां निवारणं सतत चिन्तनेन, अभ्यासेन। ततः पुनः आत्मज्ञानं दृढं भवति। आत्मज्ञानं दृढम् अस्ति, परन्तु तेन सह अहं कः इत्यपि दृढम् अस्ति। अहममुकः, अमुककुलोत्पन्नः, अमुकं कार्यं करोमि, अमुकस्थाने वसामि, मम बुद्धिः अमुकरीत्या कार्यं करोति, अमुकविषयम् अवगच्छामि, अमुकविषयं नावगच्छामि। एते अंशाः अपि दृढाः एव सन्ति। अहं मनुष्य, अहं स्त्री, अहं पुरुषः। यदा उच्यते, सामान्यतः कश्चन मादृशः यदा वदति, तदा जनाः किं वदन्ति? वयं तु गृहस्थाः स्मः, वयं तु गृहस्थाः स्मः इति एकमेव पदं किं बोधयति? अर्थात अस्माभिः एतत् सर्वं कथं शक्यते? गृहस्थः इति ज्ञानं बहु दृढमस्ति। तेन सह एकमपरमपि ज्ञानं दृढमभवत्, अहं ब्रह्मास्मि। इदानीम् अहं ब्रह्मास्मि इति ज्ञानम् अपरोक्षतया यदा भवति, तदा गृहस्थत्वं, स्त्रीत्वं, पुंत्वम् एतत् सर्वं निर्गच्छति। यथा ब्राह्मणोऽहं, क्षत्रियोऽहं, वैश्योऽहं, शूद्रोऽहं, स्त्रीहं, पुरुषोऽहम् एतत् सर्वं गच्छति, तदा नाहं ब्राह्मणः, न क्षत्रियः, न वैश्यः, न शूद्रः, न स्त्री, न पुरुषः इति बोधः भवति। अनन्तरं ब्रह्मास्मि, अनन्तरं ब्रह्मैव अस्मि, ब्रह्मैव अस्मि इति बोधः, ब्रह्म एव, ब्रह्मवित् ब्रह्म एव भवति, तदा तद्वाक्यं सिद्धं भवति। एवम् अनुसन्धान प्रक्रिया अस्ति। इदानीम् आचार्यः अग्रिमश्लोकद्वारा केचन नियमाः निदिध्यासनस्य कृते, अनुसन्धानस्य, ब्रह्मानुसन्धानस्य कृते सूचयन् अस्ति। एते नियमरूपेण सन्ति। एकवारं पश्यामः। विविक्तदेशे आसीनो विविक्तदेशे आसीनो विरागो विजितेन्द्रियः विरागो विजितेन्द्रियः भावयेदेकमात्मानम् भावयेदेकमात्मानम् तमनन्तमनन्यधीः तमनन्तमनन्यधीः विविक्तदेश आसीनो विरागो विजितेन्द्रियः भावयेदेकमात्मानम् तमनन्तमनन्यधीः विविक्तदेशे आसीनः विरागः विजितेन्द्रियः भावयेत् एकम् आत्मानं तं
अनन्तम् अनन्यधीः इति पदच्छेदः। अन्वयः विविक्तदेशे आसीनः विरागः विजितेन्द्रियः इंटू ब्रैकेट सन एवं रूपेण भूत्वा इति अर्थः। विविक्तदेशे आसीनः विरागः विजितेन्द्रियः सन अनन्यधीः। अनन्यधीः इति साधकस्य कृते अस्ति। अनन्या न अन्या इति न अन्य इति अनन्यः। अनन्या धीः बुद्धिः वर्तते यस्य सः अनन्यधीः। अनन्यधीः इत्युक्ते साधकः ध्याता इंटू ब्रैकेट साधकः अथवा ध्याता। तम एकम अनंतम आत्मानं भावयेत् इति अन्वयः। विविक्तदेशे इत्युक्ते निर्जने एकान्ते स्थाने। आसीनः इत्युक्ते उपविष्टः। विरागः इत्युक्ते निर्विषयः। विजितेन्द्रियः इत्युक्ते जितेन्द्रियः सन् जितानि विजितानि इन्द्रियाणि येन सह विजितेन्द्रियः। अनन्यधीः इत्युक्ते ब्रह्मैकचित्तः। ब्रह्म विहाय तस्य मनसि चित्ते नान्यत् किमपि वर्तते इत्यर्थः। तम इत्युक्ते तम परमात्मानं। परमात्मा एव तस्य अत्र विशेषणमस्ति एकम्। एकम् अर्थात् अद्वयम्। अनन्तं न विद्यते अन्तं यस्य सः अनन्तम्। अंतहीनम् अर्थात् लिमिटलेस सर्वव्यापकम्। आत्मानम् इत्युक्ते आत्मस्वरूपं तादृशः अहम् इत्यर्थः। भावयेत् भावना कुर्यात् इत्युक्ते ध्यायेत् इति सामान्यः पदार्थः। इत्युक्ते साधकः निदिध्यासनं कुर्यात्। अतः निदिध्यासन निमित्तं ध्यानम् एव निदिध्यासनम् इति उच्यते। निदिध्यासन निमित्तं तेन किं करणीयम्? किमस्ति? ज्ञानं प्राप्तं शास्त्रद्वारा श्रवणद्वारा संशय निवृत्तिः मननद्वारा अभूत्। इतः परं मलविक्षेपानां निवृत्तिः विपर्ययस्य निवृत्तिः करणीया अस्ति। तदर्थं तेन सततं तदेव चिन्तनीयं भवति। एकधारा तैलधारावत् तदेव ध्यानमिति उच्यते। तद निदिध्यासनं तेन करणीयम्। कथं करणीयं, कुत्र करणीयं, केन प्रकारेण करणीयं तत्सर्वमत्र भगवान् शंकराचार्यः सूचयति। अतः विविक्त देशे उपवेष्टव्यं तेन। तादृश निर्जने स्थाने उपविश्य उत्तमे शुद्धे परिसरे कुत्रचित् शान्तस्थाने उपविश्य तेन किं करणीयमस्ति? एकम् आत्मानं भावयेत्। कीदृशं? तम अनन्तम् एकम् आत्मानं भावयेत्। तस्य एव भावः तेन सदा सर्वदा करणीयः। कथं करणीयः? तस्य द्विधा अत्र स्वरूपम् उक्तमस्ति साधकस्य। एकं तु सः विरागः अर्थात् सर्व विषयाणां त्यागः तस्य भवेत्। विषय विषयधर्माः रागद्वेषादीनाम्। अतः विरक्तः विरागः भवेत्। पुनः विजितेन्द्रियः तस्य इन्द्रियाणि मनः सर्वम् इदानीं तस्य अधीने सन्ति। एवं नास्ति उपविष्टः अस्ति मनः कुत्रचित् अटितुं गच्छति, तथा नास्ति। मनः अपि तस्य अधीने अस्ति। बहूनां वर्षाणां दिनानां मासानाम् अभ्यासकारणात् इदानीं तस्य मनः बुद्धिः सर्वम् एकत्रितम् एकत्र तिष्ठति, एकस्मिन् विचारे भवति। पलायनं न करोति। एवं सः शुद्ध बुद्ध्या शुद्धात्मना शुद्धन्तःकरणेन केवलम् एकम् एव परमात्म चिन्तनं सः कुर्यात् इति तस्य कृते सूचना अस्ति।
एवम् उक्तं चेत् बहु किमपि न ज्ञातम्, अतः एकैकं पदं स्वीकृत्य विचारयामः। विविक्तदेशे आसीनः इत्युक्ते ध्यानार्थं स्थानमपि आवश्यकं भवति। तत् स्थानं ध्यानयोग्यं भवेत्। परिसरः, यस्मिन् परिसरे निधिध्यासनं कर्तुम् इच्छामः, सः परिसरः तद् योग्यः भवेत्। योग्यः भवेत् इत्युक्ते एषः विषयः प्रथम कक्षायां साधना पंचकं यदा आसीत् तत्र एषः विषयः आगतः आसीत्। केवलं पुनः स्मरणं कुर्मः। परिसरः कीदृशः भवेत्? पवित्रः भवेत्। पवित्रं वातावरणं भवेत्। शुद्धं भवेत् स्थानं। तत् स्थलं स्वच्छमपि भवेत्। निर्जनम् अर्थात् निष्कण्टकं भवेत्। निर्विघ्नं भवेत्। तत्र सुखेन उपविश्य ध्यानं कर्तुम् अवसरः यथा भवेत् तादृशं स्थानं भवेत्। यथा भगवद्गीतायाम् उक्तमेव, विविक्तदेशसेवित्वम् अरतिर्जनसंसदिः इति। इत्युक्ते तादृशं स्थानं भवेत् यत्र जनानां गमनागमनं न भवेत्, विक्षेपः न भवेत्। जनसंसदिः अरतिः, जनाः यत्र भवन्ति तत्र अस्माकं गमनं न भवेत्। वयं यत्र भवामः तत्र जनानाम् आगमनं न भवेत्। जनाः यत्र सन्ति तत्र अस्माकं गमनं न भवेत्। तद्वयमपि पथ्यं पालनीयं। निर्भयं स्थानं भवेत् इत्युक्ते जनाः न सन्ति, अन्यत् किमपि नास्ति, परन्तु पशवः सन्ति, हिंसकप्राणिनः सन्ति। सिंहः कश्चन गर्जनां करोति चेत् ध्यानं कथं भवेत्? सर्पः तत्र अटति चेत् ध्यानं कथं भवेत्? अतः हिंसकप्राणिनः इत्यादयः न भवेयुः, तादृशं स्थानं भवेत्। एवं निष्कण्टकं निर्भयं स्थानं भवेत्। परिसरः अपि दैवी परिसरः भवतु, अर्थात् देवमन्दिरम्, आश्रमः, तीर्थस्थानं, नदीतटं, शान्तं स्थलं यत्किञ्चित् अस्ति तद् भवेत्। तादृशस्थाने उपविश्य ध्यानक्रिया सहजा भवति। एतदर्थं विविक्तदेशः, विविक्तदेशसेवित्वं, विविक्तदेशे स्थाने तत्र उपवेष्टुं सूचयति। एवं चेत् गृहमपि भवितुम् अर्हति, परन्तु यदि गृहे यावदपि प्रयासं कुर्मः तावत् वातावरणं तु प्राप्तुं न शक्यते। अतः अस्माभिः मनसि चिन्तनीयम्, अस्तु गृहे स्मः, गृहस्य उत्तरदायित्वमस्ति, कार्याणि सन्ति, तानि अपि कथञ्चित् अपि निर्वोढव्यानि सन्ति। अतः कथञ्चित् समयं निष्कास्य कुत्रचित् एकस्मिन् प्रकोष्ठे यस्मिन् काले विक्षेपः नास्ति किञ्चिदपि, तादृशं कालं स्वीकृत्य भवतु नाम रात्रिकालः अपि, जनाः सर्वे सुप्ताः सन्ति, रात्रौ 1 2 उत्थाय घण्टाद्वयं घण्टात्रयम् अथवा यावत् शक्यम् उपविश्य चिन्तनं करणीयम्। तथा कर्तुं शक्यते, अथवा दिने यदा अनुकूलता भवति। एवं गृहे किञ्चित् कदाचित् अधिकं कालम् अपि स्वीकर्तुं प्रयासः करणीयः। तदा सप्ताहे वा, पक्षे वा, मासे वा एकदिनं, दिनद्वयम् अवकाशदिनं स्वीकृत्य कुत्रचित् तादृशं स्थानं गत्वा, आश्रमः अथवा तादृशपरिसरः यत्र एवमस्ति, एकान्तेन स्थित्वा चिन्तनं, पठनम्, अध्ययनम् आदिनं, जपः किमपि कर्तुं शक्यते, तत् करणीयम्। एवं वर्षे कदाचित् समयं निष्कास्य अधिकदिनानि तत्र गन्तव्यम्। एवं यदि शनैः शनैः कुर्वन्तः भवामः तदा अस्माकम् अभ्यासः अन्ततो गत्वा ईश्वरः सर्व उत्तरदायित्वात् मोचयति, अवसरं प्रकल्पयति, वयं पूर्णकालं तत् कर्तुं शक्नुमः। आहत्य एवम् अस्माकं भावना भवेत्। तदा अपि
शनैः विविक्तदेशसेवी भवितुम् अर्हति जनः इत्यर्थः। भोजनादिकमपि अनुकूलं तदनुकूलमेव भवेत्। यदि भोजनं तादृशम् अनुकूलं नास्ति तदानीमपि तादृशध्यानं चिन्तनं न शक्यते। नेत्रे निमील्य उपविशति, शीघ्रमेव निद्रा आगमिष्यति, तन्द्रा भविष्यति, आलस्यं भविष्यति। अतः भगवद्गीतायां यथा उक्तमस्ति, युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। एषः योगः एव अस्ति। आसनमपि तथा भवेत्, शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः इति भगवद्गीतायाम् उक्तं। तादृशम् आसनमपि एतद्विषये अपि अस्माभिः चिन्तितमेव अस्ति। एवं तस्य विविक्तदेशसेवित्वम् इति सिद्ध्यति। विविक्तदेशे आसीनः स्वयं कीदृशः अस्ति? विरागः। विरागः इत्युक्ते मनः प्रथमतः रागद्वेषेभ्यः मुक्तं भवेत्। मनसः शत्रुताभावः अथवा कुत्रचित् आसक्तिः तत्सर्वं न भवेत्। एषः दुरभ्यासः अस्ति। मनसः दुरभ्यासः एकवारं गच्छेत् मनः मुक्तं भवेत्, अन्यथा ध्यानक्रिया न संभवति। अतः विरागता आवश्यकी अस्ति। विजितेन्द्रियः इत्युक्ते इन्द्रियाणां स्वाभाविकी गतिः भवति। विषयं प्रति इन्द्रियाणि गच्छन्ति स्वयमेव। यथा जलम् अधः पतति तद्वत् इन्द्रियाणि अपि गच्छन्ति। एतदर्थमेव काठके कठोपनिषदि अस्ति किं? पराञ्चिखानि व्यतीर्ण स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन्। इन्द्रियाणि तथा सन्ति, विषयान् प्रति गच्छन्ति एव। तस्मात् बहिर्मुखानि इन्द्रियाणि अंतर्मुखतां न प्राप्नुवन्ति। आत्मानं परां आत्मानं न पश्यन्ति इति। एवं इन्द्रियाणां दृष्ट्या अपि इन्द्रियेषु अपि नियन्त्रणम् आवश्यकमस्ति। अतः विजितेन्द्रियः। अनन्यधीः। अनन्यधीः इत्युक्ते बुद्धिः अपि केवलम् आत्मानुसन्धानमेव कुर्यात्। बुद्धौ बाह्यः अन्तः वा एकः अपि प्रपञ्चः, विचारः, संसारः, मनसः चिन्तनं किमपि अन्यत् न भवेत्। केवलम् आत्मस्वरूप विषयकमेव चिन्तनं भवेत्, आत्मदर्शनमेव कुर्यात्। एवं विरागः विजितेन्द्रियः सन् अनन्यधीः आत्मदर्शनाकांक्षी तम एकमेव अनंतम आत्मानम् अखंडम् अद्वयं नित्यशुद्ध बुद्ध मुक्त चैतन्यम् तद अहमेव इति निरंतरं भावयेत् इति प्रक्रिया निदिध्यासनम् इति उच्यते। एवं निदिध्यासनं करणीयं भवति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवाद स्वामी जी। धन्यवाद स्वामी। धन्यवाद स्वामी जी। धन्यवाद स्वामी जी। धन्यवाद स्वामी जी। ओम ओम नारायण। स्वामी जी, एकः प्रश्नः अस्ति। अत्र भवन्तः उक्तवन्तः स्थानं शुद्धं तथैव स्वच्छमपि भवेत्। शुद्धता स्वच्छतायोः भेदः अस्ति वा? न, बहुभेदः नास्ति, परन्तु किञ्चित् अन्तरं वयं द्रष्टुं शक्नुमः। स्वच्छता किमस्ति? सामान्यतः शौचालये अपि स्वच्छता भवति। शौचालयं वयं क्लीन् स्थापयामः खलु, परन्तु
शुद्धम इति वक्तुं न शक्यते। तत्र पावित्रम् इति तया दृष्ट्या, पावित्रदृष्ट्या शुद्धम इति यदा वदामः तदा भावः भिन्नः भवति। अन्यथा वस्त्रं शुद्धं भवति, फलानि शुद्धानि भवन्ति, वयं भोजनं निर्मामः शुद्धं भवति, परन्तु यदा नैवेद्यम् अर्पयामः शुद्धानि एव फलानि स्वीकृत्य यदा भगवतः पुरतः स्थापयामः तदा किञ्चित् जलसेचनं कुर्मः। तेन जलसेचनेन तत्र तस्य शुद्धता आपादिता भवति। यद्यपि शुद्धमस्ति तथापि तस्य शुद्धता आपादिता भवति। तत् पावित्र्यं, तत् शुद्धम्। एवं किञ्चित् सूक्ष्ममन्तरम् अत्र वयं द्रष्टुं शक्नुमः। विक्षेपः इति तत् तत् पदस्य बहवः अर्थाः दृष्टाः मया। अत्र कः अर्थः स्वीकरणीयः अस्ति स्वामीजी? अत्र विक्षेपः इत्युक्ते ध्याने ब्रह्मात्मचिन्तनं प्रति यत् किमपि बाधकं भवति, यद्यपि विक्षेपस्य अर्थः एव सः अस्ति, बाधकत्वं तत्र निहितमस्ति, परन्तु विक्षेपेषु अपि भेदाः भवन्ति। भोजनसमये दूरवाणी आगच्छति चेत् भोजनकाले दूरवाणी विक्षेपरूपा अस्ति। भोजनसमये काचित् घटना घटिता, भोजनं त्यक्त्वा गन्तव्यं, विक्षेपः अभवत्। जपसमये बालः कश्चन उच्चैः रोदनं करोति, विक्षेपः भवति। इति विक्षेपेषु अपि भेदः अस्ति, तस्य कारणं भिन्नं भिन्नं भवितुम् अर्हति। ध्याने विक्षेपः इत्युक्ते तादृशं स्थानम् अस्माभिः चितं यत्र जनाः न सन्ति, अतः जनविक्षेपः नास्ति। तादृशं स्थानमपि अस्ति यत्र हिंसकप्राणिनः न सन्ति अथवा सुरक्षा अस्ति, तस्मात् सः विक्षेपः अपि नास्ति। सम्यक् आसनमपि, परिसरः अपि सम्यक् परिष्कृतः, आसनं स्थापितम्, उपविष्टवन्तः, एकस्मिन् आसने उपविष्टवन्तः, नेत्रे अपि निमीलिते, चिन्तनम् आरब्धं, परन्तु मनः कुत्रचित् गच्छति। अतः मनः यत्र गच्छति तदा मनः तस्य गमनस्य यत् कारणमस्ति तत् कारणं विक्षेपः। मनः अपि न गच्छति, बुद्धिरपि न गच्छति, चिन्तनं भवति, परन्तु निद्रा आगच्छति, आलस्यम् आगच्छति, अतः तदपि विक्षेपः। एतत् सर्वमेव उच्यते मलं, कषायः। आहत्य मलं, कषायः, विपर्ययः, एतत् सर्वमपि विक्षेपः एव इति। विपर्ययः इत्युक्ते विपरीत बोधः, विपरीत ज्ञानं। यथा अहं ब्रह्म इति योग्यं ज्ञानमस्ति, एतस्मात् विपरीतम् अहं नील, अहं स्त्री, अहं माता, अहं भगिनी, अहं पुत्री, अहम अधिकारिणी, अहम सेविका, अहम गृहिणी, अहम सखी, अहम भक्ता, अहम ध्याता, एतत् सर्वमपि विपर्ययः एव अस्ति। अतः समाधौ न तु ध्याता भवति न च ध्यानं भवति। ध्येयः अपि अस्ति इति वक्तुं न शक्यते, यतः
सर्वम् अपि तस्मिन् ध्येये लीनं भवति। अतः त्रिपुटी लयः ध्याता ध्यान ध्येय लयः परमात्म स्वरूपे आत्मा एकमात्रमेव अस्ति। ध्येयः अस्ति चेत् कश्चन ध्यानः कश्चन ध्याता भवति, काचित् क्रिया भवति ध्यानम्। अतः ध्येयः अपि तत्र न तिष्ठति, सर्वमपि एतत्त्रयमपि लयं प्राप्नोति तस्मिन् एकस्मिन् तत्त्वे। एवं तदानीं कश्चनपि दोषः तत्र नास्ति इति वक्तुं शक्यते। धन्यवादः स्वामीजी। भवतु तर्हि अग्रिमपर्याये मिलामः। अस्तु, धन्यवादः स्वामी। अस्तु।